గోవింద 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 अध्यो हिरण्यम् अध्य इत्यतेभ्यः हिरण्यम् पुनन्ति पुनन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् कस्मात् सत्यादनस्थिकेन अनस्थिकेन प्रजाः प्रवीयन्ते प्रजा इति प्रजाः प्रवीयन्ते स्थन्वतीः प्रवीयन्त इति प्रवीयन्ते अस्थन्वतीर्जायन्ते अस्थन्वतीरित्यस्थन्वतीः जायन्त इति यद्हिरण्यम् घृते घृते वधाय अवधाय जुहोति अवधायेत्यवधाय जुहोति तस्मादनस्थिकेन अनस्थिकेन प्रजाः प्रजा इति प्रजाः प्रवीयन्ते वीयन्ते स्थन्वतीः अस्थन्वतीर्जायन्ते अस्थन्वतीरित्यस्थन्वतीः जायन्त एतद्वै वा अग्नेः प्रियम् धाम धामयते यद्घृतम् तेजः तेजो हिरण्यमियम् इयन्ते ते शुक्रतनोः तनूरिदम् वर्चः वर्च इति इत्याह आह सतेजसमेव सतेजसमिति स तेजसम् एवैनम् तेन सतनुम् करोति सतनुमिति स तनुम् करोत्यथो अथो इत्यथो संभरति भरत्येव एवैनम् यदबद्धमवदध्यात् अवदध्याद्गर्भाः अवदध्यादित्यवदध्यात् गर्भाः प्रजानाम् परापातुकाः प्रजानामिति प्रजानाम् परापातुका स्युः परापातुका इति परापातुकाः स्युर्बद्धमव अवदधाति दधाति गर्भाणाम् धृत्यै
यज्ञम् बध्नाति बध्नाति प्रजानाम् प्रजननाय प्रजानामिति प्रजानाम् प्रजननाय वाक् प्रजननायेति प्रजननाय वाग्वै वा एषा यत् सोमक्रयणीजुः सोमक्रयणीति सोमक्रयणी जूरसि असीति इत्याह आहयत् यद्धि हि मनसा जपते तत् तद्वाचा वाचा वदति धृता मनसेति इत्याह आह मनसा हि वाग्धृता जुष्टा विष्णवे विष्णव इति इत्याह आह यज्ञो वै विष्णुः विष्णुर्यज्ञायैव येनाम् जुष्टान् करोति तस्यास्ते ते सत्यसवसः प्रसवे सत्यसवस इति सत्यसवसः प्रसव इति प्रसवे इत्याह आह सवितृप्रसूतामेव सवितृप्रसूतामिति सवितृप्रसूता एव वाचमव अवरुन्धे काण्डे वै काण्ड इति काण्डे वै क्रियमाणे यज्ञगुम् रक्षागुंसि जिघागुम् सन्त्येषः एष खलु वै वा अरक्षोहतः पन्थाः अरक्षोहत इत्यरक्षः पन्थायः अग्नेश्च सूर्यस्य चक्षुषा आरुहमग्नेः रक्ष्णः कणीनिकामिति इत्याह आहयः अरक्षोहतः पन्थाः अरक्षोहत इत्यरक्षः पन्थास्तम् तगुम् समारोहति वाक् समारोहतीति आरोहति वाग्वै वा एषा यत् सोमक्रयणीचित् सोमक्रयणीति सोमक्रयणी चिदसि असि मनासि असीति इत्याह आह शास्त्येव तस्मात् शिष्टाः प्रजाः प्रजा जायन्ते प्रजा इति प्रजाः जायन्ते चिदसि असीति
इत्याह आहयते यद्धि हि मनसा मनसा चेतयते चेतयते तत् तद्वाचा वाचा वदति वदति मना मनासि असीति इत्याह आहयते यद्धि हि मनसा मनसाभिगच्छति अभिगच्छति तत् अभिगच्छतीत्यभिगच्छति तत् करोति करोति धीः धीरसि असीति इत्याह आहयते यद्धि हि मनसा मनसा ध्यायति ध्यायति तत् तद्वाचा वाचा वदति वदति दक्षिणा दक्षिणासि असीति इत्याह आह दक्षिणा दक्षिणा हि शेषा येषा यज्ञिया यज्ञियासि असीति इत्याह आह यज्ञिया यज्ञियामेव एवैनाम् एनां करोति करोति क्षत्रिया क्षत्रियासि असीति इत्याह आह क्षत्रिया क्षत्रिया हि शेषा येषादितिः अदितिरसि अस्युभयतः शीर्ष्णि उभयतः शीर्ष्णीति उभयतः शीर्ष्णीत्युभयतः शीर्ष्णि इत्याह आहयते यदेव एवादित्यः आदित्यः प्रायणीयः प्रायणीयो यज्ञानाम् प्रायणीय इति प्रायणीयः यज्ञानामादित्यः आदित्य उदयनीयः उदयनीयस्तस्मात् उदयनीय इत्युत अयनीयः तस्मादेवम् एवमाह आहयते यदबद्धा अबद्धा स्यात् स्यादयता अयता स्यात् स्याद्यत् यद्पदिबद्धा परिबद्धानुस्तरणी परिबद्धेति परिबद्धा अनुस्तरणी स्यात् अनुस्तरणीत्यनुस्तरणी स्यात् प्रमायुकः प्रमायुको यजमानः प्रमायुक इति प्रमायुकः यजमानः स्यात् स्याद्यत् यत्कर्णगृहीता कर्णगृहीता वार्त्रघ्नी कर्णगृहीतेति कर्णगृहीता वार्त्रघ्नी स्यात् वार्त्रघ्नीति वार्त्रघ्नी स्यात् सः स वा वान्यम् अन्यम् जिनीयात् जिनीयात् तं वा वान्यः अन्यो जिनीयात् जिनीयान्मित्रः मित्रस्त्वा परिबध्नातु बध्नात्विति इत्याह आह मित्रः मित्रो वै शिवः शिवो देवानां तेनैव एनां परिबध्नाति बध्नाति पूषा पूषाध्वनः अध्वनः पातु पात्विति इत्याह आहेयम् इयं वै पूषा इमामेव एवास्याः अस्या अधिपामकः अधिपामित्यधिपाम् हरः समष्ट्यै समष्ट्या इन्द्राय
समष्ट्या इति समष्ट्यैः इन्द्रायाध्यक्षाय अध्यक्षायेति अध्यक्षायेत्यधिक्षाय इत्याह आहेन्द्रम् इन्द्रमेव एवास्याः अस्या अध्यक्षम् करोति अध्यक्षमित्यधिक्षम् करोत्यनु अनुत्वा त्वा माता माता मन्यतामनु अनुपिता पितेति इत्याह आहानुमतया अनुमतयैव अनुमतयेत्यनुमतया एवैनया एनया क्रीणाति सा देवी देवम् अच्छेहि इहीति इत्याह आह देवी ह्येषा देवः सोम इन्द्राय सोममिति इत्याह आहेन्द्राय हि सोम आक्रियते यत् आक्रियते एतद्यजुः यजुर्न ब्रूयात् पराच्येव एव सोमक्रयणीति रुद्रस्त्वा वर्तयत्विति इत्याह आह रुद्रो वै क्रूरो देवानां तमेव अस्यै परस्तात् दधात्यावृत्यै क्रूरम् आवृत्यावृत्यै क्रूरमिव वै वा एतत् करोति यद्रुद्रस्य कीर्तयति मित्रस्य पथेति इत्याह आह शान्त्यै वाचा वै वा एष विक्रीणीते यः सोमक्रयण्या स्वस्ति सोमक्रयण्येति सोमक्रयण्या स्वस्ति सोमसखा पुनः सोमसखेति सोमसखा पुनरा येहि सह रय्येति इत्याह आह वाचैव एव विक्रीय पुनः विक्रीयेति विक्रीय पुनरात्मन् वाचम् धत्तेऽनुपदासुकास्य अनुपदासुकेत्यनुपदासुका अस्य वाग्भवति यः य एवं वेदेति वेद षट्पदान्यनुनि निक्रामति षडहं वाक् षडहमिति षट् अहं वाङ् नाति अधिवदति
वदत्युत उत संवत्सरस्य संवत्सरस्यायने संवत्सरस्येति संवत्सरस्य अयने यावती यावत्येव एव वाक् वाक्ताम् तामव अवरुन्धे रुन्धे सप्तमे सप्तमे पदे पदे जुहोति जुहोति सप्तपदा सप्तपदा शक्वरी सप्तपदेति सप्तपदा शक्वरी पशवः पशवः शक्वरी शक्वरी पशून् पशूनेव एवाव अवरुन्धे रुन्धे सप्त सप्त ग्राम्याः ग्राम्याः पशवः पशवः सप्त सप्तारण्याः आरण्याः सप्त सप्त छन्दागुंसि छन्दागस्युभयस्य उभयस्यावरुध्यै अवरुध्यैवस्मि अवरुध्याइत्यवरुध्यै अस्यसि असि रुद्रा रुद्रासि असीति इत्याह आह रूपम् रूपमेव एवास्याः अस्या एतत् एतन्महिमानम् महिमानम् याचष्टे याचष्टे बृहस्पतिः याचष्ट इति वि आचष्टे बृहस्पतिस्त्वा त्वा सुम्ने सुम्ने रण्वतु रण्वत्विति इत्याह आह ब्रह्म ब्रह्म वै वै देवानाम् देवानाम् बृहस्पतिः बृहस्पतिर्ब्रह्मणा ब्रह्मणैव एवास्मै अस्मै पशून् पशूनव अवरुन्धे रुन्धे रुद्रः रुद्रो वसुभिः वसुभिरा वसुभिरिति वसुभिः आचिकेतु चिकेत्विति इत्याह आहावृत्यै आवृत्यै पृथिव्याः आवृत्यादित्यावृत्यै पृथिव्यास्त्वा मूर्धन् मूर्धन्ना आजिघर्मि जिघर्मि देवयजने देवयजन इति देवयजने इत्याह आह पृथिव्याः पृथिव्या हि शेषः एषमूर्धा मूर्धा यद्देवयजनम् देवयजनमिडायाः देवयजनमिति देवयजनम् इडायाः पदे पद इति इत्याह आहेडायै इडायैः शेतत् एतद्वदम् पदं यत् यत्सोमक्रयण्यै सोमक्रयण्यै घृतवती सोमक्रयण्या इति सोमक्रयण्यै घृतवती स्वाहा घृतवतीति घृतवती स्वाहेति इत्याह आहयत् यदेव एवास्यै अस्यै पदात् पदात् घृतम् घृतमपीड्यत अपीड्यत तस्मात् तस्मादेवम् एवमाह आहयत् यदध्वर्युः अध्वर्युरनग्नौ अनग्नावाहुतिम् आहुतिम् जुहुयात् आहुतिमित्याहुतिम् जुहुयादन्धः अन्धोऽध्वर्युः अध्वर्युः स्यात् रक्षागुंसि रक्षागुंसि यज्ञम् यज्ञगुं हन्युः
अन्युर्हिरण्यम् हिरण्यमुपास्य उपास्य जुहोति उपास्येत्युप अस्य जुहोत्यग्निपति अग्निवत्येव अग्निपतीत्यग्निपति एव जुहोति जुहोति नान्धः अन्धोऽध्वर्युः अध्वर्युर्भवति भवति न यज्ञम् यज्ञगुं रक्षागुंसि रक्षागुंसि घ्रन्ति घ्रन्ति काण्डे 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 वै काण्डे काण्ड इति काण्डे काण्डे वै क्रियमाणे क्रियमाणे यज्ञम् यज्ञगुं रक्षागुंसि रक्षागुंसि जिघागुंसन्ति जिघागुंसन्ति परिलिखितम् परिलिखितगुं रक्षः परिलिखितमिति परिलिखितम् रक्षः परिलिखिताः परिलिखिता अरातयः परिलिखिता इति परिलिखिताः अरातय इति इत्याह आह रक्षसा रक्षसामपहत्यै अपहत्या इदम् अपहत्या इत्यपहत्यै इदमहम् अहगुं रक्षसः रक्षसो ग्रीवाः ग्रीवा अपि कृन्दामि कृन्दामि यः योऽस्मान् अस्मान् द्वेष्टि द्वेष्टियम् यञ्च च वयम् द्विष्मः द्विष्म इति इत्याह आह द्वौ वाव पुरुषौ पुरुषौ यञ्च चैव एव द्वेष्टि द्वेष्टि यः यश्च चैनम् एनं द्वेष्टि द्वेष्टि तयोरेव एवानन्तरायम् अनन्तरायम् ग्रीवाः अनन्तरायमित्यनन्तः आयम् ग्रीवाः कृन्दति कृन्दति पशवः पशवो वै सोमक्रयण्यै सोमक्रयण्यै पदम् सोमक्रयण्या इति सोमक्रयण्यै पदम् यावत्मूतगुंसम् यावत्मूतमिति यावत् मूतम् सम्भवति भवति पशूनेव एवाव अवरुन्धे रुन्धेऽस्मे अस्मे रायः अस्मे राय इति सम्भवति भवत्यात्मानम् आत्मानमेव एवाध्वर्युः अध्वर्युः पशुभ्यः पशुभ्यो न पशुभ्य इति पशुभ्यः नान्तः अन्तरेति एति त्वे रायः त्वे इति त्वे राय इति यजमानाय प्रयच्छति यच्छति यजमाने यजमान एव रयिन् दधाति तोते रायः राय इति पत्न्या अर्धः अर्धो वै एषः एष आत्मनः आत्मनो यत्पत्नी यथा गृहेषु निधत्ते तादृक् निधत्त इति निधत्ते तादृगेव त्वष्टीमती ते सपेय
सपेयेति इत्याह आह त्वष्टा त्वष्टा वै पशूनां मिथुनानां रूपकृत् रूपमेव एव पशुषु दधाति अस्मै वै लोकाय गार्हपत्य इति गार्हपत्यः धीयते मुष्मै अमुष्मा आहवनीयो यत् आहवनीय इत्याहवनीयः गार्हपत्य उपवपेत् गार्हपत्य इति गार्हपत्ये उपवपेदस्मिन् उपवपेदित्युपवपेत् अस्मिन् लोके पशुमान् स्यात् पशुमानिति पशुमान् स्याद्यत् आहवनीये मुष्मिन् आहवनीय इत्याहवनीये अमुष्मिन् लोके पशुमान् स्यात् पशुमानिति पशुमान् स्याद्भयोः उपवपति उभयोरेव एनं लोकयोः पशुमन्तं करोति पशुमन्तमिति पशुमन्तं करोतीति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति विचित्य सोमा विचित्य इति विचित्यः सोमा न विचित्या सोमो वै ओषधीनां राजा तस्मिन् यदापन्नं ग्रसितम् आपन्नमित्यापन्नम् ग्रसितमेव अस्य तद्यत् यद्विचिनुयात् विचिनुयाद्यथा विचिनुयादिति विचिनुयात् यथा स्यात् ग्रसितं निष्खिदति तादृक् निष्खिदतीति निःखिदति तादृगेव तद्यत् यन्न न विचिनुयात् विचिनुयाद्यथा विचिनुयादिति विचिनुयात् यथा आपन्नं विधावति आपन्नमित्यापन्नं विधावति तादृक् विधावतीति विधावति तादृगेव तत्क्षोधुकः क्षोधुकोऽध्वर्युः अध्वर्युः स्यात् क्षोधुकः क्षोधुको यजमानः सोमविक्रयन् सोमम्
सोम विक्रयन्निति सोम विक्रयन् सोमगुं शोधय शोधयेति इत्येव एव ब्रूयात् ब्रूयाद्यदि यदीतरम् इतरं यदि यदीतरम् इतरमुभयेन उभयेनैव एव सोमविक्रयणम् सोमविक्रयणमर्पयति सोमविक्रयणमिति सोम विक्रयणम् अर्पयति तस्मात् तस्मात् सोमविक्रयी सोमविक्रयी क्षोधुकः सोमविक्रयीति सोम विक्रयी क्षोधुको ऋणः अरुणोः अस्मात् स्माः आहौपवेशिः औपवेशिः सोमक्रयणे औपवेशिरित्यौपवेशिः सोमक्रयण एव सोमक्रयण इति सोमक्रयणे एवाहम् अहम् तृतीयसवणम् तृतीयसवणमव तृतीयसवणमिति तृतीयसवणम् अवरुन्धे रुन्ध इति पशूनाम् चर्मन्मिमीते मिमीते पशूनेव एवाव अवरुन्धे रुन्धे पशवः पशवो हि तृतीयगुं सवणम् सवणय्यम् यम् कामयेत पशुः अपशुः स्यादिति इत्यक्षतः रक्षतस्तस्य तस्य मिमीतर्क्षम् वै वा अपशव्यमपशुः अपशुरेव भवति यम् कामयेत पशुमान् स्यात् पशुमानिति पशुमान् स्यादिति इति लोमतस्तस्य तस्य मिमीतैतत् एतद्वै पशूनागुं रूपगुं रूपेणैव एवास्मै पशूनव अवरुन्धे रुन्धे पशुमानेव पशुमानिति पशुमान् एव भवत्यपामन्ते अन्ते क्रीणाति सरसमेव सरसमिति सरसम् एनं क्रीणात्यमात्यः अमात्योऽसि असीति इत्याह अमैव एनं कुरुते शुक्रः शुक्रस्ते ग्रहः ग्रह इति इत्याह आह शुक्रः शुक्रो हि यस्य ग्रहः ग्रहो यादि महिमानमेव एवास्य अच्छयादि अच्छयादि याति तस्मादनो बाह्यगं समे अनोबाह्यमित्यनः बाह्यं समे जीवनं यत्र खलु वै एतगुं शीर्ष्णा हरन्ति तस्मात्
शीर्षहार्यम् शीर्षहार्यम् गिरौ शीर्षहार्यमिति शीर्षहार्यम् गिरौ जीवनम् अभित्यम् यम् देवम् देवगुम् सवितारमिति इत्यभिच्छन्दसा अधिच्छन्दसर्चा अधिच्छन्दसेत्यति छन्दसा ऋचा मिमीतेति छन्दाः अधिच्छन्दा वै अधिच्छन्दा इत्यति छन्दाः वै सर्वाणि छन्दागुंसि सर्वेभिरेव एवैनम् छन्दोभिर्मिमीते छन्दोभिरिति छन्दःभिः मिमीते वर्ष्म वै वा एषा छन्दसा यदधिच्छन्दाः अधिच्छन्दा यत् अधिच्छन्दा इत्यति छन्दाः यदधिच्छन्दसा अधिच्छन्दसर्चा अधिच्छन्दसेत्यति छन्दसाः ऋचा मिमीते वर्ष्मैव एवैनम् एनकुम् समानानाम् करोत्येकयैकया एकयैकयोत्सर्गम् एकयैकयेत्येकया उत्सर्गम् मिमीते उत्सर्गमित्युत्सर्गम् श्रियः कान्ताय कल्याणनिधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द ॐ नमो